इन्द्रस्य वृष्णो इन्द्रस्य वृष्णो इन्द्रस्य वृष्णो इन्द्रस्य वृष्णो इन्द्रस्य वृष्णो इन्द्रस्य वृष्णो वरुणस्य राज्ञ वरुणस्य राज्ञ वरुणस्य राज्ञ वरुणस्य राज्ञ वरुणस्य राज्ञ वरुणस्य राज्ञ इन्द्रस्य वृष्णो वरुणस्य राज्ञ इन्द्रस्य वृष्णो वरुणस्य राज्ञ इन्द्रस्य वृष्णो वरुणस्य राज्ञ इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् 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 मरुतोगुं शर्ध उग्रम् मरुतागुं शर्द उग्रम् मरुतोगुं शर्ध उग्रम् मरुतागुं शर्द उग्रम् मरुतोगुं शर्ध उग्रम् मरुतागुं शर्द उग्रम् आदित्यानाम् मरुतोगुं शर्ध उग्रम् आदित्यानाम् मरुतागुं शर्द उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतोगुं शर्ध उग्रम् मरुतागुं शर्द उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतोगुं शर्ध उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुं शर्द उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतोगुं शर्ध उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुं शर्द उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतोगुं शर्ध उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुं शर्द उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतोगुं शर्ध उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुं शर्द उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतोगुं शर्ध उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुं शर्द उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतोगुं शर्ध उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुं शर्द उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतोगुं शर्ध उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुं शर्द उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतोगुं शर्ध उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुं शर्द उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतोगुं शर्ध उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुं शर्द उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतोगुं शर्ध उग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम्
वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्ध उग्रम् महामनसा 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 भुवनच्यवानान् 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 घोषो देवानान् घोषो देवानान् घोषो देवानान् घोषो देवानान् घोषो देवानान् घोषो देवानान् जयतामुधस्तात् जयतामुदस्तात् जयतामुधस्तात् जयतामुदस्तात् जयतामुधस्तात् जयतामुदस्तात् महामनसां भुवनच्यवानान् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् घोषो देवानां जयतामुदस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्ध उग्रम्
महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुधस्तात् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्द उग्रम् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुधस्तात् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्द उग्रम् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुधस्तात् अस्माकमिन्द्रस् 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 संवृतेषु ध्वजे संवृतेषु ध्वजे संवृतेषु ध्वजे संवृतेषु ध्वजे संवृतेषु ध्वजे संवृतेषु ध्वजे अस्माकमिन्द्रस् संवृतेषु ध्वजे अस्माकमिन्द्रस् संवृतेषु ध्वजे अस्माकमिन्द्रस् संवृतेषु ध्वजे अस्माकमिन्द्रस् संवृतेषु ध्वजे वस्माकय्या श्वस्माकय्या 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 समृतेषु ध्वजेष्वस्माकय्या संवृतेषु ध्वजे श्वस्माकय्या समृतेषु ध्वजेष्वस्माकय्या संवृतेषु ध्वजे श्वस्माकय्या अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्या अस्माकमिन्द्रः संवृतेषु ध्वजे श्वस्माकय्या इषवस्ता जयन्तो इषवस्ता जयन्तु इषवस्ता जयन्तो इषवस्ता जयन्तु इषवस्ता जयन्तो इषवस्ता जयन्तु इषवस्ता जयन्तो इषवस्ता जयन्तु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तो अस्माकमिन्द्रः संवृतेषु ध्वजे श्वस्माकय्या इषवस्ता जयन्तु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तो अस्माकमिन्द्रः संवृतेषु ध्वजे श्वस्माकय्या इषवस्ता जयन्तु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तो अस्माकमिन्द्रः संवृतेषु ध्वजे श्वस्माकय्या इषवस्ता जयन्तु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तो अस्माकमिन्द्रः संवृतेषु ध्वजे श्वस्माकय्या इषवस्ता जयन्तु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तो अस्माकमिन्द्रः संवृतेषु ध्वजे श्वस्माकय्या इषवस्ता जयन्तु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तो अस्माकमिन्द्रः संवृतेषु ध्वजे श्वस्माकय्या इषवस्ता जयन्तु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तो अस्माकमिन्द्रः संवृतेषु ध्वजे श्वस्माकय्या इषवस्ता जयन्तु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तो अस्माकमिन्द्रः संवृतेषु ध्वजे श्वस्माकय्या इषवस्ता जयन्तु
अस्माकमिन्दः समृतेष्वद्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकमिन्दः समृतेष्वद्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकमिन्दः समृतेष्वद्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकमिन्दः समृतेष्वद्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकमिन्दः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकं वीरा अस्माकं वीरा अस्माकं वीरा अस्माकं वीरा अस्माकं वीरा अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा उत्तरे भवन्त्वस्मानुदेवा उत्तरे भवन्त्वस्मानुदेवा उत्तरे भवन्त्वस्मानुदेवा उत्तरे भवन्त्वस्मानुदेवा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु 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 अस्माकं वीरा अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु अवताहवेषु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा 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 अवताहवेषु
अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्तापयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ताजयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु अस्माकमिन्द्रः समितेषु ध्वजेष्वस्माकं या इषवस्ताजयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु इन्द्रस्य वृष्णो वरुणस्य राज्ञा आदित्यानां मरुतागुं शर्द उग्रम् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् अस्माकमिन्द्रः समितेषु ध्वजेष्वस्माकं या इषवस्ताजयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्द उग्रम् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ताजयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्द उग्रम् महामनसां भुवनच्यवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ताजयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु आशुशिशानो वृषभो न युध्नो घनः क्षोभणश्चर्षणीना संक्रन्दनो निमिष एकवीरः शतगुं सेना अजयत् साकमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्चवनेन दृष्टुना तदिन्द्रेण जयत तत्सह द्वैयुधो नर इषुहस्तेन वृष्णा सैषु हस्तैः शनिशङ्गिभिर्वशे सग्रस्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित् सोमपाबाहुषद्यो ऊर्ध्वदन्वा प्रतिहिता बिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रमृणो युधा जयन्नस्माकमेत्यवितारथाना गोत्रभिदङ्गो विदं वज्रबाहुञ्जयन्तमज्म प्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो नुसगुं रभध्वम् विज्ञायस्तवीरः प्रवीरः सहस्रान् वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित अभिगोत्राणि सहसागाहमानो दायो वीरः शतमन्युरिन्द्रः दुश्चवनः पृतनाषाढयुध्योऽस्माकगुं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जय
वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञा आदित्यानां मरुतागुं शर्द उग्रम् महामनसां भुवनच्यवानान् घोषो देवानान् जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तो अस्माकौ वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु आशुशिशानो वृषभो न युध्मो घना गणः शोभनश्चर्षणीनाम् संक्रन्दनो निमिष एकवीरश्चतगुंसेना अजयत् साकमिन्द्रः सङ्क्रन्दनेनानिमिषेण जिष्णुना युत्कारेण जिश्चवणेन धृष्णुना तदिन्द्रेण जयत तत्सह द्वंयुधो नर इषु हस्तेन वृष्णा स इषु हस्तैः सनिषङ्घिभिर्वशी सग्स्रष्टा सयुध इन्द्रो गणेन सगुंसृष्टचित्सोमपा बाहुशर्द्य अध्वदन्वा प्रतेदा विरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेन प्रमृणो युधा जयन्नस्माकमेध्य विदारधाना गोत्रविदङ्गो विदौ वज्रबाहुञ्जयन्तमज्म प्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायोऽनुसगुं रभध्वम् बलविज्ञायस्तविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजाजैत्रमिन्द्ररथमादिष्टगोवित् अभिगोत्राणि सहसा गाहमानो दायो वीरशतमन्युरिन्द्रः दुश्चवणः प्रदनाषाढयुध्योऽस्माकगुंसेना अवतु प्रयुप्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्द उग्रम् महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्तात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु आशुशिशानो वृषभो न युध्मो घना घनः क्षोभनश्चर्षणीनाम् संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयत् साकमिन्द्रः संक्रन्दनेनानिमिषेण जिष्णुना युत्कारेण दुश्चवणेन धृष्णुना तदिन्द्रेण जयत तत्सह द्वंयुधो नर इषु हस्तेन वृष्णा स इषु हस्तैः सनिषङ्गिभिर्वशी सग्स्रष्टा सयुध इन्द्रो गणेन सगुंसृष्यजित्सोमपा बाहुशर्द्यो ददन्वा प्रतीताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रमृणो युधा जयन्नस्माकमेध्य विदारधाना गोत्रविदङ्गो विदौ वज्रबाहुञ्जयन्
यन्तमज्म प्रमृणन्तमोजसा इमगुं स जाता अनुवीरयध्वमिन्द्रगुं सखायो नुसगुं रभध्वम् बलविज्ञाय सविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिदत्त्वा सहोजा चैत्रमिन्द्ररथमादिष्टगोवित अभिगोत्राणि सहसागाहमानो दायो वीरः शतमन्नुरिन्द्रः दुश्चवणः पृतनाषाढयुज्योऽस्माकगुंसेन अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पते दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतो गुंशर्ध उग्रम् महामनसां भुवनच्चवानां घोषो देवानां जयतामुधस्तात् अस्माकमिन्दः समृतेषु द्वयेष्वस्माकं या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु